गर्भ उवाच नमस्ते गणनाथाय ब्रह्मणे ब्रह्मरूपिणे अनाथानां प्रणाथाय विघ्नेशाय नमो नमः। ज्येष्ठराजाय देवाय देवदेवेश मूर्तये अनादये परेशाय चादिपूज्याय ते नमः। सर्वपूज्याय सर्वेषां सर्वरूपाय ते नमः। सर्वादये परब्रह्मान् सर्वेशाय नमो नमः। गजाकार स्वरूपाय गजाकारमयाय ते गजमस्तकधाराय गजेशाय नमो नमः। आदिमध्यान्तभावाय स्वानन्दपतये नमः। आदिमध्यान्तहीनाय त्वादिमध्यान्तगाय ते सिद्धिबुद्धिप्रदात्रे च सिद्धिबुद्धिविहारिणे सिद्धिबुद्धिमयायैव ब्रह्मेशाय नमो नमः। शिवाय शक्तये चैव विष्णवे भानुरूपिणे मायिनां माययानाथ मोहदाय नमो नमः। किं स्तौमि त्वां गणाधीश यत्र वेदादयो परे योगिनः शान्तिमापन्ना अतस्त्वां प्रणमाम्यहम्। रक्ष मां गर्भदुःखात्वं त्वामेव शरणागतम् जन्ममृत्युविहीनं वै कुरुष्वते पदप्रियम्। इति श्रीमन्मुद्गले महापुराणे नवमखण्डे श्रीगणनाथस्तोत्रम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यतिदेवल्लभास्म्यहम्। ईश्वर उवाच शृणुदेवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिहर्गैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः तिष्ठुप्छन्दन्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुधरजठरं नागयज्ञोपवीतं
देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु, फालं पातु गजाननः, नेत्रे गणपतिः पातु, गजकर्णः श्रुती मम। कपोलौ गणनाथास्तु, घ्राणं गन्धर्वपूजितः, मुखं मे सुमुखः पातु, चिबुकं गिरिजासुतः, जिह्वां पातु गणक्रीडो, दन्तान् रक्षतु दुर्मुखः, वाचं विनायकः पातु, कण्ठं पातु मदोत्कटः, स्कन्दौ पातु गजस्कन्दो, बाहू मे विघ्ननाशनः, हस्तौ रक्षतु हेरम्बो, वक्षः पातु महाबलः, हृदयं मे गणपति, उदरं मे महोदरः, नाभिं गम्भीरहृदयो, पृष्ठं पातु सुरप्रियः, कटिं मे विकटः पातु, गुह्यं मे गुहपूजितः, ऊरु मे पातु कौमारं, जानुनी च गणाधिपः, जङ्घे जयप्रदः पातु, गुल्फौ मे दुर्जटिप्रियः, चरणौ दुर्जयः पातुर्साङ्गं गणनायकः, अमेदो मेऽग्रतः पातु, प्रमोदः पातु पृष्ठतः, दक्षिणे पातु सिद्धीशो, वामे विद्याधरार्चितः, प्राच्यां रक्षतु मां नित्यं, चिन्तामणिविनायकः, आग्नेय्यां वक्रतुण्डो मे, दक्षिणस्यामुमासुतः, नैऋत्यां सर्वविघ्नेशो, पातु नित्यं गणेश्वरः, प्रतीच्यां सिद्धिदः पातु, वायुव्यां गजकर्णकः, कौबेर्यां सर्वसिद्धीशो, ईशान्यामीशनन्दनः, ऊर्ध्वं विनायकः पातु, अधो मूषकवाहनः, दिवागो क्षीरधवलः पातु नित्यं गजाननः, रात्रौ पातु गणक्रीडो, सन्ध्ययोऽसुरवन्दितः, पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा, ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः, सत्वं रजस्तमो वाचं, बुद्धिं ज्ञानं स्मृतिं दयां, धर्मं चतुर्विधं लक्ष्मीं, लज्जां कीर्तिं कुलं वपुः, धनधान्यगृहान् दारान्, पुत्रान् पौत्रान् सखींस्तथा, एकदन्तोऽवतु श्रीमान्, सर्वतः शङ्करात्मजः, सिद्धिदं कीर्तिदं देवी, प्रपठेन्नियतः शुचिः, एककालं द्विकालं वा, त्रिकालं वापि भक्तितः, न तस्य दुर्लभं किञ्चित्, त्रिषु लोकेषु विद्यते, सर्वपापविनिर्मुक्तो, जायते भुवि मानवः, यं यं कामयते मर्त्यः, सुदुर्लभमनोरथं, तं तं प्राप्नोति सकलं, षण्मासान्नात्र संशयः, मोहनस्तम्भनाकर्षमारणोच्चाटनं वशं, स्मरणादेव जायन्ते नात्र कार्या विचारणा, सर्वविघ्नहरे देवीं, ग्रहपीडानिवारणं, सर्वशत्रुक्षयकरं, सर्वापत्तिनिवारणं, धृत्वेदं कवचं देवी, यो जपेन्मन्त्रमुत्तमं, न वाच्यते सविघ्नौघैः, कदाचिदपि कुत्रचित्, भूर्जे लिखित्वा विधिवद्धारयेद्यो नरः शुचिः, एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्, एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं, यो धारयेन्महेशानि, न विघ्नैरभिभूयते, गणेशहृदयं नाम कवचं सर्वसिद्धिदं, पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता, न प्रकाश्यं महेशानि, कवचं यत्र कुत्रचित्, दातव्यं भक्तियुक्ताय, गुरुदेवपराय च, इति श्रीरुद्रयामले पार्वती परमेश्वर संवादे एकाक्षर गणपति कवचं सम्पूर्णम्।